गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु महासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सद्गुरुचरणारविन्दाभ्यां नमः। भूषणविकास श्रीधर्मपुरनिवास दुष्टसंहार नरसिंह दुरितदूर धर्मपुरी लक्ष्मी नृसिंह परब्रह्मणे नमः। आनो भद्रः क्रतभोजन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सतमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्रोजो यतां देवानां रातिरभिनो निवर्तताम् देवानां सख्यमुपसेदिमा भयं देवानाय प्रतिहन्तु जीवसे तान् पूर्वया निविदा आहूमहे वयं भगं मित्रमदितिं दक्षमश्रिधम् अर्यमणं वरुणं सोममश्विना सरस्वती नः सुभगामयस्करत् तन्नो वातो मयो भुवात् भेषजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना कृणतं दिष्ण्यायुवम् तमीशानं जगतस्थस्तु शस्पतिं धियं चिन्वमवसे होमहे वयं पूषाणो यथा वेदसामसद्वृधे रक्षिता पायुरलब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पुरुषदश्वा मरुतः पृश्निमातरः शुभं यावानो विदधेषु जग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिर्व्यशेम देवहितं यदायुः शतमिन्नो शरदो अन्तिदेवायत्रानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषदायुर्गन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। ओम शांति शांति शांति।